भक्तों, क्या आपको ऐसा लगता है कि आपकी किस्मत कहीं रुक गई है? रोग और दुर्भाग्य की दीवारें आपको सफलता की धूप तक नहीं पहुंचने दे रही हैं। तो आज रविवार का दिन उस सूर्य देव का दिन माना जाता है जो इस सृष्टि का आत्मविश्वास और जीवन शक्ति का स्रोत है। आज हम उनका सिर्फ मंत्र ही नहीं सुनेंगे, बल्कि सूर्य की उस शक्ति को अपने भीतर भरेंगे जिससे आपका दुर्भाग्य 3 सेकंड में भस्म हो जाएगा। भक्तों, जैसा कि ज्योतिष विज्ञान कहता है, जब आपका सूर्य बलवान होता है तो आपको यश, उच्च पद और निरोगी काया स्वतः मिलती है। दुर्भाग्य, रोग और असफलता सब कमजोर सूर्य के लक्षण हैं। लेकिन आज का यह मंत्र सीधे आपके आत्मा की ऊर्जा को जागृत करता है। जब आप इस मंत्र को सुनते हैं तो आप अपने भीतर सोई हुई दैवीय शक्ति को आदेश देते हैं कि वह आपकी किस्मत को चमकाए, क्योंकि यह इस आत्म शक्ति का स्रोत है जो आपको रोग और दुर्भाग्य दोनों पर विजय दिलाएगा। भक्तों, अब हम उस दिव्य स्तुति और मंत्र का पाठ करेंगे जो ग्रहों के राजा सूर्य देव को समर्पित है। भक्तों, अपनी आंखें बंद करें और सूर्य देव पर ध्यान केंद्रित करके इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुनें। अगर आप सिर्फ 3 सेकंड भी अपनी चेतना को इस ध्वनि पर स्थिर कर लेते हैं तो आप खुद महसूस करेंगे कि आपके शरीर में सूर्य के हजारों किरणों का प्रकाश भर रहा है और रोग और दुर्भाग्य को जला रहा है। सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरम ह्रीं हरम सह सूर्याय आरोग्यम देहि मे दुर्भाग्याग्निमनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरम ह्रीं हरम सह सूर्याय आरोग्यम देहि मे दुर्भाग्याग्निमनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरम ह्रीं हरम सह सूर्याय आरोग्यम देहि मे दुर्भाग्याग्निमनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरम ह्रीं हरम सह सूर्याय आरोग्यम देहि मे दुर्भाग्याग्निमनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरम ह्रीं हरम सह सूर्याय आरोग्यम देहि मे दुर्भाग्याग्निमनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरम ह्रीं हरम सह सूर्याय आरोग्यम देहि मे दुर्भाग्याग्निमनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याण कारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः
एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्ररथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा
ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोककल्याणकारकः एकचक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्रकिरणो देवः सर्वज्ञानप्रदायकः सौभाग्यं नित्यमारोग्यं देहि मे भास्कर प्रभो। ॐ हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा।
ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। ग्रहाणामादिरादित्यः लोक कल्याणकारकः एक चक्र रथो यस्य स मे विष्णुर्नमस्कृतः सहस्र किरणो देवः सर्वज्ञान प्रदायकः सौभाग्यं नित्यम् आरोग्यं देहि मे भास्कर प्रभो। ओम हरं ह्रीं हरं सह सूर्याय आरोग्यं देहि मे दुर्भाग्याग्निनाशाय स्वाहा। अपने जीवन से रोग और दुर्भाग्य को हमेशा के लिए दूर करना है तो आप अपना कर्म सही रखें और रविवार से शुरू करते हुए 108 दिन तक नित्य दिन एक बार इस मंत्र पाठ को पूरा सुनें। मंत्र को लाइक, वीडियो को शेयर करें और अगर आप इस दरबार में पहली बार पधारे हैं तो इस चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजाएं। सूर्य देव का ध्यान करें और भरोसा रखें, आपका जीवन हमेशा आरोग्य और खुशहाल रहेगा भक्तों।